वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतम्। मम नाम चिरावूरि कृष्णानन्तपद्मनाभः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गान्धी परिसरे शृङ्गेरीस्थे व्याकरणविभागे प्राध्यापकत्वेन कार्यं करोमि। सम्प्रति वयं परिभाषेन्दुशेखरे सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषायाः अवशिष्टं भागं पठामः। अस्य पाठ्यांशस्य मुख्याः अंशाः एते भवन्ति। परिभाषायाः निष्कृष्टः अर्थः कः, अर्थात् स्वप्रवृत्तेः पूर्वं यः सन्निपातः तस्य भङ्गो वा अथवा स्व अतिरिक्तनिमित्तकस्य शास्त्रस्य प्रवृत्तौ यः सन्निपातः भज्यते तादृशः सन्निपातभङ्गः अत्र ग्राह्यो वा इति विविच्यते अस्मिन् पाठे। एवं रामाय इत्यत्र दोषः कथं प्रसज्यते इति, एवमेव आतिदेशकसन्निपातविघाताभावः यदि आश्रीयते तर्हि सन्निपातपरिभाषायाः प्रवृत्तिः भवति वा। एवं पूर्वत्रासिद्धीयं यत् कार्यं तस्मिन् विषये अस्याः प्रवृत्तिः भवति न वा। एवं परिभाषायाः अनित्यत्वप्रदर्शनं, तत्र अनित्यत्वज्ञापकम्, एवं अनित्यत्वे परिगणितानां फलानां विवरणम् इति एते प्राधान्येन मुख्याः अंशाः वर्तन्ते अस्मिन् पाठे। पूर्वस्मिन् पाठे तिस्रः परिभाषाः पठिताः अस्माभिः। ताश्च क्वचित् स्वार्थिकाः प्रकृतितो लिङ्गवचनान्यतिवर्तन्ते इति, तथा तस्याः परिभाषायाः प्रयोजनानि, समासान्तविधिरनित्यः इति परिभाषा, एवञ्च युवोरनाको इति सूत्रप्रोक्त सुपथी नगरी इति भाष्यकाराणां प्रयोगः कथं साध्यते इति, एवं सन्निपातपरिभाषायाम् अर्धं भागः पूर्वत्र अस्माभिः पठितः। सम्प्रति अवशिष्टः भागः अस्माभिः पठ्यते। परिभाषायाः निष्कृष्टः अर्थः एवं भवति। ययोः सम्बन्धं निमित्तीकृत्य यः विधिः प्राप्नोति तादृशसम्बन्धविघातकस्य विधेः स्व अतिरिक्तस्य स्वयम् अनिमित्तं भवति इति। अर्थात् रामाय इत्यत्र राम इति प्रातिपदिकात् ङे प्रत्यये कृते राम ङे इति स्थिते ङेर्यः इत्यनेन यादेशे कृते राम या इति जाते, ततः सुपिचा इत्यनेन दीर्घे रामाय इति। किन्तु स्वातिरिक्तस्य शास्त्रस्य स्वयम् अनिमित्तम् इति अनिवेशे राम ङे इति दशायाम् अदन्ताङ्ग ङे प्रत्ययसन्निपातेन जातः यादेशः। किन्तु इदानीं यादेशेनैव अदन्ताङ्ग ङे प्रत्ययसन्निपातविघातः नष्टः, यतः यादेशे कृते ङे इति प्रत्ययस्य आनुपूर्वी नश्यते। अतः ययोः सन्निपातं निमित्तीकृत्य यः विधिः प्राप्नोति प्राप्यमाणविध्यतिरिक्तविधेः निमित्तं न स्यात् इत्यर्थः। एवञ्च प्रकृते राम ङे इत्यत्र ङेर्यः इत्यनेन यादेशे कृते राम ङे इति सन्निपातस्य विघातः जायमानश्चेदपि तदतिरिक्तशास्त्रस्य निमित्तत्वं न स्यात् इति। कष्टायक्रमणे इत्यनेन परिभाषायाः अप्रवृत्तिस्वीकृता इति तु अन्यो विषयः।
सम्प्रति यादेशो न स्यात् इति आपाद्यते। सर्वत्र च सन्निपातपरिभाषा न प्रवर्तेत। कुतः? ययोः सम्बन्धं निमित्तीकृत्य यो विधिः प्रवर्तते तेनैव विधिना तत्र सन्निपातविघातस्य सत्वात्। रामाय इत्यत्र दोषः एवं प्रदर्श्यते। राम ङे इति दशायां ङेर्यः इत्यनेन यादेशे कृते सुपिच इत्यनेन दीर्घे रामाय इति रूपम्। अत्र अदन्ताङ्ग ङे प्रत्ययसन्निपातेन यादेशः जातः। तत्र ययादौ सुपिपरे अदन्तस्याङ्गस्य दीर्घः इत्युक्तं। किन्तु अदन्तत्व प्रातिपदिकत्व सन्निपातेन जातः यादेशः अदन्तप्रातिपदिकविघातक दीर्घविधिं प्रति निमित्तं न स्यात्। अतः अत्र सन्निपातपरिभाषा विरोधः वर्तते इति। अनन्तरं सन्निपातपरिभाषा अनित्या इति अयं दोषः वार्यते। किन्तु ततः पूर्वम् अन्तरङ्गयादेशदृष्ट्या बहिरङ्गः दीर्घः असिद्धः भवति। अतः सन्निपातपरिभाषा विरोधः नास्ति खलु इति प्रकृते उच्यते। तत् कथम्? अन्तरङ्गः यादेशः, दीर्घः बहिरङ्गः वर्तते इति। कथं तस्य अन्तरङ्गत्वम् इत्युक्ते अनैमित्तिकतया यादेशस्य अन्तरङ्गत्वम् एवं परनिमित्तिकतया दीर्घस्य बहिरङ्गत्वम्। एवञ्च अन्तरङ्गे यादेशे कृते बहिरङ्गस्य दीर्घस्य असिद्धत्वात् सन्निपातपरिभाषा विरोधः अत्र नास्ति खलु इति। किन्तु वस्तुतः दीर्घस्य प्रवृत्तिः जाता। अतः अत्र आरोपेपि प्रयोजनं न किञ्चित् भवति। तर्हि जातः यः दीर्घः तद्विषये इयं परिभाषा न प्रवर्तते इति। किञ्च जातबहिरङ्गासिद्धत्वे प्रमाणं नास्ति। यतोहि असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गमसिद्धम् इति उच्यते। प्रकृते अन्तरङ्गकार्यं जातम्। अतः अन्तरङ्गकार्ये कृते तत्र बहिरङ्गस्य असिद्धत्वे न किञ्चित् प्रमाणं नापि सम्प्रतिपन्नः दृष्टान्तः। प्रकृते अन्तरङ्गयादेशः कृतः एवञ्च कृते तदानीं बहिरङ्गदीर्घस्य असिद्धत्वकथनेन किमपि प्रयोजनं नास्ति। एवञ्च रामाय इत्यत्र सन्निपातपरिभाषा विरोधः अस्त्येव, तथा च अनुपपत्तिः वर्तते। कथम् इति चेत् अत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गयादेशदृष्ट्या तत्रापि कृतस्य अन्तरङ्गस्य यादेशस्य दृष्ट्या बहिरङ्गः दीर्घः असिद्धः इति वक्तुं न शक्यते। एवञ्च सन्निपातपरिभाषा विरोधः अस्ति इति हेतोः रामाय इति रूपं न प्राप्नोति इति चेत् तथा न। एवं स्थिते अतिदेशेन सन्निपातविघाताभावविषये एषा परिभाषा प्रवर्तते उत न वा इति विचारः क्रियते। न प्रवर्तते इति सिद्धान्तः। परिभाषायाः अप्रवृत्तिकस्थलेषु नदीह्रस्वत्वं सम्बुद्धिलोपस्य इत्युदाहृतम्। नदी इत्यस्मात् प्रातिपदिकात् सुप्रत्यये सम्बुद्धौ एङ्ह्रस्वात् अम्बार्थनद्योर्ह्रस्वः इत्यनेन ह्रस्वे एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सुलोपे हे नदी इति रूपम्। अत्र सम्बुद्धिन्निमित्तीकृत्य ह्रस्वः प्रवर्तते। एवञ्च अयम् ईकारः ह्रस्वत्वं प्राप्य सम्बुद्धिविघातक सुलोपं प्रति निमित्तं न भवेत्, तथापि तत्र लोपः क्रियते। अतः एवं सन्निपातपरिभाषायाः अत्र सञ्चारः वर्तते। अर्थात् सम्बुद्धिलोपः सुलोपं प्रति निमित्तं न स्यात्। एवम् अस्यां दशायां
भाष्ये इदं वचनमारब्धं नदीह्रस्वत्वं सम्बुद्धिलोपस्य इति। कृन्मयजन्तसूत्रे परिभाषायाः अंगीकारे प्राप्ताः ये दोषाः तत्र इदं वचनं पठितम्। अत्र ह्रस्वानन्तरं श्रौतस्थानविद्भावेन दीर्घान्तत्वम् आनेतुं न शक्यते। यतोहि दीर्घान्तत्वम् आनेयञ्चेत् तत्र दीर्घत्वरूपधर्मः अल्पव्याप्यः भवति इति हेतोः तं स्थानवद्भावेन तत्रापि श्रौतस्थानवद्भावेन आनेतुं न शक्नुमः। अतः आनुमानिकस्थान्यादेशभावः स्वीकर्तव्यः। यदि तथा स्वीक्रियते तर्हि सन्निपातविघातः न जातः खलु इति। आनुमानिकस्थानवद्भावः कथम् इति चेत् दीर्घान्तस्य नदी इत्यस्य स्थाने नदी इति ह्रस्वान्तः आदेशः। एवञ्च सन्निपातविघात अभावादेव परिभाषायाः अप्रवृत्तिः तथा च परिगणितेषु तत्परिगणनं व्यर्थम्। अतः आनुमानिकस्थान्यादेशभावेन अत्र सन्निपातविघाताभावः आनीयते इति चेत् भाष्ये तत्र परिगणनवैयर्थ्यभिया इयं परिभाषा आतिदेशिकसन्निपातविघाताभावविषये न प्रवर्तते इति निश्चीयते। किञ्च सन्निपातपरिभाषा उपजीव्यविरोधस्य अयुक्तत्वात् न्यायमूला वर्तते, अशास्त्रीया भवति। स्थानवद्भावस्तु शास्त्रीयः। अतः स्थानवद्भावः अत्र आनेतुं कथं शक्यः? यतोहि हे नदी इत्यत्र सन्निपातविघातः जात एव। कथम् इति चेत् सुलोपः कृतः। एवञ्च अशास्त्रीयस्थानवद्भावविषये शास्त्रीयस्थानवद्भावः कथं प्रवर्तते? एवञ्च अशास्त्रीयसन्निपातपरिभाषाविषये स्थानवद्भावः कथं प्रवर्तते इति चेत् उच्यते अशास्त्रीयायाः अस्याः परिभाषायाः विषये यदि शास्त्रीयः स्थानवद्भावः न भवति इति यदि उच्यते तर्हि अशास्त्रीयायाः अस्याः परिभाषायाः विषये असिद्धं बहिरङ्गमन्तरङ्गे इति शास्त्रीयः परिभाषारूपः विषयः कथं सञ्चार्यते? एवञ्च अशास्त्रीये प्रवृत्तिः न भवति इति वक्तुं न शक्यम्। तर्हि पूर्वत्रासिद्धीये इयं प्रवर्तते उत न इति सम्प्रति विचार्यते। दुहधातोः क्तप्रत्यये दादेर्धातोर्घः इति सूत्रेण घत्वे झषस्तथोर्धोधः इति सूत्रेण तकारस्य धत्वे जस्त्वे दुग्धम् इति रूपम्। तत्र झषस्तथोः धोधः इत्यनेन धत्वं कृतम्। इदं धत्वं त्रिपाद्यां वर्तते। धत्वं कृत्वा जस्त्वं क्रियते। तर्हि धत्वं कृत्वा यदि जस्त्वं स्यात् जस्त्वमपि त्रिपाद्यामेव वर्तते। अर्थात् दुह् ता इत्यवस्थायां दुघ् ता इति जाते इदानीं तस्य झषन्तत्वमागतमिति हेतोः तकारस्य धत्वं क्रियते। अत्र झषन्तत्वमादाय निष्पन्नः प्रत्ययतकारस्य स्थाने यः धकारः सः आगत्य जस्त्वं प्रति निमित्तं जायमानः वर्तते। अतः एवं न स्यात्। किन्तु अत्र रूपं तु दुग्धम् इति कृतजस्त्वस्यैव वर्तते। अतः दादेर्धातोर्घः इत्यनेन घत्वे धत्वे जस्त्वं प्रति निमित्तता न स्यात्, तथापि क्रियते इति हेतोः पूर्वत्रासिद्धीयविषये इयं परिभाषा न प्रवर्तते इति आश्रयणीयम्। किञ्च कष्टायक्रमणे इति निर्देशेन इयं परिभाषा अनित्या। कष्ट इत्यस्मात् ङे प्रत्यये यादेशे कष्ट या इति जाते सुपिचा इत्यनेन दीर्घे कृते एव कष्टाय इति रूपं भवति। कष्टायक्रमणे इति पाणिनेः सूत्रम्। कष्टं पापम् इति
पापं कर्तुम् उत्सहते इत्यर्थः विवृतः। कष्टाय इति निर्देशः तत्र कृतः। तर्हि अत्र सन्निपातपरिभाषायाः सञ्चारे दीर्घः न स्यात्, तथापि दीर्घरूपनिर्देशेन कष्टाय इति रूपेण निर्देशेन अत्र परिभाषा अनित्या इति ज्ञायते। सुपिच इति दीर्घविषये अनित्या इति प्रकृते एतावता ज्ञापिता। किञ्च सन्निपातविघातकशास्त्रं कीदृशं भवेत् इत्यपि प्रकृते उच्यते। अर्थात् आधये आधेः इत्यादिषु कृन्मेजन्तः इति सूत्रे भाष्ये अव्ययसंज्ञा प्राप्नोति इति ततश्च लुक् स्यात् इति आपाद्य तत्र लुकं वारयितुम् इयं परिभाषा आश्रिता। अत्र अयमेकः विशेषः वर्तते। घेर्ङिति इति सूत्रे उभयोः उपादानं वर्तते इति। आङ्पूर्वक धाधातोः उपसर्गे घोः किः इत्यनेन किप्रत्यये आ धा कि इति जाते ककारस्य इत्संज्ञा लोपाभ्याम् अपहारे आतो लोप इति च इत्यनेन आकारस्य लोपे आधि इति वर्तते। इ इति इकारः कृत्, तस्य इकारस्य घेर्ङिति इत्यनेन गुणः क्रियते। अर्थात् किप्रत्ययस्य कृत्वात् कृत्यध्यतसमासाश्च इति प्रातिपदिकसंज्ञाम् आश्रित्य ङे प्रत्यये कृते घेर्ङिति इत्यनेन गुणः कृतः। तर्हि स एव कृत् पूर्वं यः इकाररूपेण वर्तते तस्य इदानीम् एकाररूपता प्राप्ता। तथा च कृन्मेजन्तः इत्यनेन अव्ययसंज्ञायां ङे प्रत्ययस्य लुकि प्राप्ते अनया परिभाषया सः दोषः वारितः। किन्तु घेर्ङिति इति सूत्रे घिसंज्ञकस्य ङितिसुपि गुणः इत्युक्तम्। तत्र ययोः सम्बन्धं निमित्तीकृत्य जायमानः विधिः तयोः उभयोरपि उपादानं वर्तते। नाम घेः इत्यपि वर्तते, एवं ङिति इत्यपि वर्तते। एवञ्च अव्ययसंज्ञाम् आश्रित्य लुकि कृते ङित्प्रत्ययस्य विनाशः वर्तते इति हेतोः सन्निपातपरिभाषायाः विषयः तादृशः भवतु यत्र उभयोरुपादानं। सुपिच इति सूत्रे तु सुपिपरे दीर्घः विधीयते इति उच्यते, किन्तु अतः इति अनुवर्तते। एवञ्च तत्र सूत्रे उपादानं नास्ति। प्रत्यासत्या ज्ञापकपर भाष्यात् यत्र उभयोः उपादानं वर्तते तत्रैव इयं परिभाषा प्रवर्तते इति चेत् तथा सर्वत्र भाष्ये नास्ति। यतोहि दाक्षिः इत्यत्र वर्णाश्रयः प्रत्ययः वर्णविचालस्यानिमित्तं दाक्षिः इत्युक्तं। तत्र दक्ष इत्यस्मात् प्रातिपदिकात् अत इ इत्यनेन इ प्रत्यये दक्ष इ इति जाते तत्र अदन्तत्वप्रातिपदिकत्वसन्निपातेन जातः इ प्रत्ययः तादृशसम्बन्धविघातक यस्येति च इति लोपविधिं प्रति निमित्तं न स्यात् इत्युक्ते न ह्यत्र प्रत्ययः वर्णविधिं प्रति निमित्तं कस्तर्हि अंगसंज्ञा इत्युक्तम्। अंगसंज्ञा अत्र सम्बन्धविघातक विधिः वर्तते। तर्हि तेन अंगसंज्ञा उभौ आश्रित्य प्रवर्तते इति उक्तम् इति। तथा च अंगसंज्ञा अत्र सन्निपातविघातिका इति यः पक्षः सोपि अग्रे खण्डितः। एतावता किमागतम् इत्युक्ते दाक्षिः इत्यत्र अदन्तत्वप्रातिपदिकत्वसन्निपातेन जातः इ प्रत्ययः तादृशसम्बन्धविघातक यस्येति लोपः इति विधिं प्रति निमित्तं न स्यात्। एवञ्च तस्मिन् सूत्रे अंगसंज्ञा अनिमित्तम् इति यत् समाधानम् उक्तं तदानीम् अंगसंज्ञाविधायक शास्त्रे
यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गम् इति शास्त्रे उभयोः उपादानं नास्ति। तत्र अंगसंज्ञाविधायकसूत्रे अदन्तस्यैव अंगसंज्ञा इति हि नोक्तम्। अतः अयम् अर्थः उभयोः उपादाने एव इयं परिभाषा प्रवर्तते इति नाश्रयणीयः। एवं स्थिते कुम्भकारः इत्यत्र चतुर्थ्येकवचने भ्यस्प्रत्यये बहुवचने झल्येत् इत्यनेन एत्वे कृते कुम्भकारे भ्यस् इति जाते अत्र अणः कृत्वात् सम्प्रति एजन्तत्वाच्च अव्ययादाप्सुपः इति लुक् प्राप्नोति इत्याशङ्क्य अदन्ताङ्गझलादिबहुवचनं निमित्तीकृत्य जायमानम् एत्वम् अव्ययसंज्ञासम्पादनद्वारा तद्विघातक लुकं प्रति निमित्तं न भवति। अतः लुक् अनया परिभाषया वारयितुं शक्या। लुक् अनया परिभाषया वारयितुं शक्यः, किन्तु भाष्ये तथा वारणं न कृतम्। अव्ययसंज्ञायाः वारणं कृतं, तद् असङ्गतं खलु इति चेत् उच्यते। लुका साक्षात् सन्निपातविघातः जायते, अव्ययसंज्ञा च परम्परया निमित्तं वर्तते। अर्थात् यत्र अव्ययसंज्ञा वर्तते तत्र लुक् भवति, किन्तु परम्परया प्राप्तायाः अव्ययसंज्ञायाः अपि प्रयोजनान्तरं वर्तते इति। अर्थात् लुक् रूपप्रयोजनं मास्तु, किन्तु अन्यत् प्रयोजनं भवतु। एवञ्च परम्परया प्राप्तायाः अव्ययसंज्ञायाः अपि अनया परिभाषया वारणं शक्यम् इति भाष्यतात्पर्यम्। अर्थात् लुगेकवाक्यतापन्नायाः अव्ययसंज्ञायाः निषेधः उक्तश्चेदपि तद् एकमेव प्रयोजनम् इति वक्तुं न शक्यम् इति हेतोः अकजे अकच् प्रत्ययप्राप्तिः अपि वक्तुं शक्या। कुतः यद्यव्ययसंज्ञा स्यात् तर्हि अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इत्यनेन अकच् प्रत्ययः भवति। तर्हि लुग् मास्तु, किन्तु अव्ययसंज्ञा भवतु। अव्ययसंज्ञायाः प्रयोजनं तु अकच् प्रत्ययः इति वक्तुं न शक्यते। कुतः अनया परिभाषया अव्ययसंज्ञा न भवति इति यतः भाष्यकारैः उक्तम्, अतः साक्षात् परम्परया वा स्वनिमित्तसन्निपातविघातकस्य स्वयम् अनिमित्तं न भवति इत्यर्थः ज्ञायते। तथा च अव्ययसंज्ञायाः अपि अनया निषेधः सिद्ध्यति, नो चेत् तत्र अकच् स्यात्। अत्र कार्यकालपक्षे अकजैकवाक्यतापन्ना अव्ययसंज्ञा वर्तते। यतः संज्ञास्थले परिभाषास्थले च यथोद्देशं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषम् इति पक्षद्वयं वर्तते। यथोद्देशपक्षे अव्ययसंज्ञायाः निषेधात् अकज्वारणेपि कार्यकालपक्षे यावन्ति विधिसूत्राणि भवन्ति तावन्ति संज्ञासूत्राण्यपि पुनः पुनः उपप्लवन्ते। तथा च अत्र पक्षे लुक्शास्त्रैकवाक्यतापन्नायाः अव्ययसंज्ञायाः बाधेपि अकजैकवाक्यतापन्नायाः अव्ययसंज्ञायाः प्रवृत्तिः स्यादेव इति चेत् न। यतः अकजैकवाक्यतापन्ना अव्ययसंज्ञा विभक्तिनिरपेक्षतया प्रवर्तते, तथा च अन्तरङ्गा भवति। बहुवचने झल्येदिति एत्वं झलादिविभक्तिं निमित्तीकृत्य प्रवर्तते इति हेतोः तदेत्वं बहिरङ्गं भवति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया बहिरङ्गस्य एत्वस्य असिद्धत्वेन कुम्भकारेभ्यः इत्यत्र अव्ययसंज्ञा न भवति। कुतः तत्र अव्ययसंज्ञायाः निषेधात्। एवं घेर्ङिति इति गुणस्य असिद्धत्वेन आधये इत्यत्र एकारान्तत्वाभावात् अव्ययसंज्ञा न भवत्येव इति यद् वक्तुं न शक्यते। यतः तस्याः संज्ञायाः गुणाद्यपेक्षया अन्तरङ्गत्वाभावात् उभयोरपि शब्दतः सुभाश्रयत्वात्। यतोहि अव्ययसंज्ञा वा अथवा उभयोरपि शब्दतः सुभाश्रयत्वात् एत्वविधावपि घेर्ङिति इत्यत्र च
उभयत्रापि शुभाश्रयत्वं वर्तते। पूर्वं सा परिभाषा अनित्या इत्युक्तं सन्निपातपरिभाषा। तत्रापि कष्टायक्रमणे इति निर्देशेन, तेन निर्देशेन सुपिचा इति दीर्घविषये सा अनित्या इति तत्र उक्तं। सम्प्रति नयासयोः इति निर्देशेन अस्याः परिभाषायाः अनित्यत्वम् उच्यते। यच्छब्दात् सुप्रत्यये त्यदादीनामः इति सूत्रेण अत्वे अतो गुण इत्यनेन पररूपे य सु इति जाते टाप् प्रत्यये सवर्णदीर्घे हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुलोपे या इति रूपम्। एवमेव तदोस्सस्सावनन्त्ययोः इत्यनेन सत्वे कृते तच्छब्दात् सावपि स्त्रियां सा इति रूपं भवति। या च सा च इत्यनयोः द्वन्द्वे कृते तस्य षष्ठे एकवचने न यासयोः इति रूपं। तत्र यदि इयं परिभाषा नित्या स्यात् तर्हि अत्वे कृते विभक्तिनिमित्तीकृत्य अत्वे कृते त्यदादीनामः इत्यनेन अयम् अकारः टापं प्राप्य विभक्तिलोपं प्रति निमित्तं न स्यात्। तर्हि निमित्तं न स्यात् चेत् तर्हि या इति रूपं न स्यात्। या इति रूपस्य अभावे यासयोः इति रूपं न स्यात्। अतः अत्र या अर्थात् विसर्गस्य श्रवणं स्यात्, तथा च यासयोः इति रूपं न स्यात्। तथा च नयासयोः इति निर्देशेन इयम् अनित्या इति बोध्यते। अनित्यत्वेपि यानि फलानि वर्तन्ते अस्याः परिभाषायाः तानि भाष्यकारैः कण्ठरवेण उक्तानि। वर्णाश्रयः प्रत्ययः वर्णविचालस्यानिमित्तं दाक्षिः इति एकं प्रयोजनम्। एतेषु सर्वत्र एकमेव समाधानम्, इयं परिभाषा अनित्या, अतः इदानीं वक्ष्यमाणाः सर्वेपि दोषाः वार्यन्ते। दक्षा इ इत्यवस्थायाम् अदन्तत्वप्रातिपदिकत्वसन्निपातेन जातः ई प्रत्ययः प्रातिपदिकस्य अदन्तत्वविघातक यस्येति च इति विधिं प्रति निमित्तं न स्यात् अनित्यत्वात् वार्यते। परिभाषायाः आत्वं पग्वुधेः क्रापयति इत्युक्तम्। अर्थात् क्रीङ् धातोः णिच् प्रत्यये क्री इ इत्यवस्थायां क्रीञ्जीणाण्णौ इति सूत्रेण आत्वं विधीयते। तथा च आत्वे कृते क्रा इ इति। ततश्च अर्तिह्रि व्लीरि क्नुयि क्ष्माय्यातां पुङ्णौ इत्यनेन पुगागमे क्राप् इ इति जाते। तस्मात् लटि तिपि शपि गुणे अयादेशे क्रापयति इति। अत्र आत्वे कृते णिच् प्रत्ययन्निमित्तीकृत्य आत्वं प्रवर्तते। आत्वे कृते आदन्तत्वविघातक पुग्विधिं प्रति निमित्तता न स्यात् आत्वस्य, किन्तु अत्र परिभाषा अनित्या इति आत्व पुग्विधिः भवति। एवं पुग्ह्रस्वत्वस्य अदीदपत् इति। दाधातोः णिच् प्रत्यये अर्तिह्रि व्लीरि क्नुयि क्ष्माय्यातां पुङ्णौ इत्यनेन पुगागमे दा इ इत्यत्र पुगागमे दापि इति जाते आकारान्तसन्निपातेन अयं पुगागमः ह्रस्वं प्रति निमित्तं न स्यात्। अर्थात् निजन्तात् लुङि च्लिप्रत्यये च्लेः निसृदृश्रुभ्यः कर्तरिचङ् चङादेशे दाप् इ आ ति इत्यवस्थायां नौचङ्युपुधाया ह्रस्वः इति ह्रस्वः भवति। किन्तु आकारान्ततां निमित्तीकृत्य पुगागमः आगतः। अयम् आगत्य उपधाभूतस्य आकारस्य ह्रस्वत्वं सम्पादयति। अतः एवं तस्य
निमित्तता एवं तस्य निमित्तता न स्यात् तथापि परिभाषा अनित्यत्वेनैव इदमपि समाधेयम्। एवं त्यदाद्यकार स्टाब् विधेः या सा इत्युक्तम्। यच्छब्दात् पूर्वोक्तरीत्या सुप्रत्यये त्यदाद्यत्वे पररूपत्वे गुण या सु इति जाते अत्र विभक्तिनिमित्तीकृत्य अयम् अकारः जायमानः वर्तते। सः विभक्तेः लोपं प्रति निमित्तं न स्यात् इति पूर्वमुक्तं। प्रकृते त्यदादीनामः इत्यनेन अत्वं विभक्तिं निमित्तीकृत्य जायमानं वर्तते। तत्र अकारान्ततां सम्प्राप्य पुनः टापं प्रति निमित्तं जायमानं वर्तते एतद् अत्वं। तर्हि टापा किं भवति इत्युक्ते प्रातिपदिक प्रत्यययोः मध्ये अयम् आगच्छति इति हेतोः अयं मध्ये तत्सम्बन्धविघातकः भवति। अत्रापि तर्हि अयं विधिर्न स्यात्। तथा च परिभाषायाः अनित्यत्वेनैव अयमपि दोषः वार्यते। एवमेव पपिवान् इत्यत्रापि पाधातोः लिटि लिटः स्थाने क्वस्वादेशे क्वसु इति जाते लिटिधातोरनभ्यासस्य इत्यनेन द्वित्वे पापा वस् इति जाते वसु क्वसु प्रत्ययस्य कृत्वात् प्रातिपदिकत्वे सुप्रत्यये पापा वस् सु इति जाते तत्र वस्वैकाजाद्घसाम् इत्यनेन इडागमः विधीयते। तत्रापि नियमशास्त्राणां विधिमुखेन प्रवृत्तिः इति पक्षे इदं प्रयोजनं। तथा च पपा इ वस् इति वर्तते। इदानीम् इडागमे कृते आतोलोप इति च इत्यनेन आकारस्य लोपः भवति। तथा च इड्विधिः आकारलोपस्य निमित्तं न स्यात्। यतोहि वस्वैकाजाद्घसाम् इत्यत्र आदन्तत्वन्निमित्तीकृत्य अयम् इडागमः आगतः। इदानीम् अत्र इडागमं प्राप्य आतोलोप इति च इति आकारलोपविधिं प्रति अयम् इट् निमित्तं न स्यात्। समाधानं तदेव अनित्यत्वेनैव वारणीयम् इति। एवमेव ह्रस्वनुड्भ्यां मतुप् इत्यत्रापि अग्नि इत्यस्मात् प्रातिपदिकात् मतु प्रत्यये तत्र अङ्गेर्निर्नलोपश्च इत्यनेन अग्निशब्दः अन्तोदात्तः। एवं ततः परस्य मतु प्रत्ययस्य ह्रस्वनुड्भ्यां मतुप् इत्यनेन ह्रस्वान्ताद् अन्तोदात्तात् परस्य नुटश्च परस्य मतुपः उदात्तत्वं भवति इति। तथा च अग्नि इत्यत्र इकारस्य उदात्तत्वं निमित्तीकृत्य मतुमकारोत्तरवर्त्यकारस्य उदात्तता विधीयते। सः उदात्तः भवति चेत् शेषनिघातेन अनुदात्तं पदमेकवर्ज्यम् इत्यनेन तत्र शेषनिघातेन अग्नि इत्यत्र इकारस्य अनुदात्तत्वं स्यात्। तर्हि यद् उदात्तत्वं निमित्तीकृत्य मतुकारस्य उदात्तता आगता सा पुनः अग्नि इत्यत्र इकारस्य उदात्तत्वविघातक अनुदात्तत्वं प्रति निमित्तं न स्यात्। अर्थात् अत्रापि परिभाषायाः अनित्यत्वेनैव वारणम्। एवमेव परमवाचा इत्यत्रापि अन्तोदात्ताद् उत्तरपदात् अन्यतरस्याम् अनित्यसमासे इत्यनेन नित्याधिकारविहित समासात् अन्यत्र यद् उत्तरपदम् अन्तोदात्तम् एकाच् तः परा तृतीयादिविभक्तिः अन्तोदात्ता वा इति अर्थः। तस्य विभक्त्युदात्तस्वरः विधीयते तेन। एवञ्च परमवाचा इत्यत्र विभक्त्युदात्तस्वरः अनया परिभाषया शेषनिघातस्य निमित्तं न स्यात्। एवं शेषनिघातस्वरः न प्राप्नोति। परिगणनादेव अयं दोषः वारणीयः। एवं नदीह्रस्वत्वं सम्बुद्धिलोपस्य हे नदी कुमारी इत्युक्तं। सम्बुद्धिलोपस्यापि निमित्तता न स्यादिति। येङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सम्बुद्धेर्लोपः क्रियते। नदी सु इत्यवस्थायाम् अम्बार्थनद्योर्ह्रस्वः इत्यनेन ह्रस्वे कृते येङ्ह्रस्वात् सम्बुद्धे इत्यनेन सुलोपः
भवति। अत्र सुप्रत्यय ईकारान्तप्रातिपदिकसन्निपातेन जातः ह्रस्वः सुप्रत्ययविघातकलोपविधिं प्रति येङ् सम्बुद्धेः इति लोपविधिं प्रति निमित्तं न स्यात्। परिभाषायाः अनित्यत्वेनैव वारणम्। एवमेव यादेशो दीर्घत्वस्य इति कष्टाय इति कष्ट ङे इत्यवस्थायां यादेशे यादेशः दीर्घं प्रति निमित्तं न स्यात्, यतः अदन्तत्वं दीर्घे सति नश्यति इति। परिभाषायाः अनित्यत्वेनैव अयमपि दोषः वारणीयः। तर्हि दोषाः अपि सन्ति, प्रयोजनान्यपि सन्ति परिभाषायाः। परिभाषा आश्रयणीया वा न वा इति प्राप्ते भाष्यकारैः उक्तं न हि भिक्षुकाः सन्ति इति स्थाल्यो नाधिश्रियन्ते, न हि मृगाः सन्ति इति यवाः नोप्यन्ते इति। अर्थात् भिक्षुकाः सन्ति इति स्थाल्यः नाधिश्रियन्ते इति नास्ति, मृगाः सन्ति इति यवाः नोप्यन्ते इति नास्ति। प्रतिविधेयं दोषेषु प्रतिविधानञ्च परिभाषायाः अनित्यत्वाश्रयणमेव।